गणेशाय नम श्री सरस्वत नम श्री, श्री वेदपुरुषा नम गुरुभ्यो नम वक्रतुंड महाकाय सूर्यकोटिमिघ्न कुर मे देंस्यु सर्वदा गणनाथ सरस्वती रविशुक्रबृहस्पतीं पंचायता संस्मरे नित्यं वेदवाणी प्रवर्तयेत गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर महेश गुरु गुरस्साक्षात्ब्रह्म तस्म श्रीगुरव नमकार प्रौढ़मूल क्रम पदसहितस्तीर्णशाखा ऋक्पतर साम पुष्पो यजुरिखफल समेतो समे द्विजमदुबगण सेव्यमान प्रभाते मध्ये सायं सुचरित चरित गो वेद वृक्षा ओं भूर्भुवा स्वाहा हरि ओ गण गणपतिगु हवामहे प्रियाना प्रियपतिगु हवामहे निधीनाधिपतिगु निधी हवामहे बसो मम आहजा निग गर्भधमासी गर्भधम अंबिका मंत्रा हम अम्बे अम्बिके बालिके नमानयति नयति कष्टनम् सस्तेश्वर काहा सुभद्रिका अंकाम्पी लवासीनिम्म संध्या मंत्रा हा तत्रादौ तिलक मंत्रा हा सुचक्षा अहमक्षी भूया सगुं सुवर्चा मुखेन सुश्रुतकर्णाभ्यां भूया सम् बस्मधारण मंत्रहम् त्रयायुक्त जमा दगने हे कशियपस्य त्रयायुक्तम् जद्दे शिखाबन्धनमन्त्रः मानस्तोकेतनये मान आयुखि मानो गोखुमानो अश्वे खुरीरिखाः मानो अब्बधीरे हविखमन्ताः सदमित्वा ह वामहे रुद्राक्षधारणमन्त्रः त्र्यंबकंजाहे सुगंधि पुष्टिवर्धन उर्बारुक बंधनान्मृतोर्मुक्षीयृतात गायत्री मंत्र मनसी पवित्रधारण मंत्र पवित्रे स्थो वैष्णव्यौ सवीतुर्वा प्रसव उत्पूरम्छिद्रेण पवित्रेण सूर्य सेश्मी ते पवित्रपते पुने तच्छकेयम् मजनमंत्रा आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे जो वा शिवतमो रसस्तस्य भाजयते ह उशतीरिव मातराः तस्मा अरङ्गमामवोजस्य क्षयाय जिन्वथ आपो जनयथा च नाः जलग्रहणनिषेचनमन्त्राः सुमित्रियान आप ओखधयाः सन्तु दुर्मित्रियास्तस्मै सन्तु जोस्मान्द्वेष्टिजञ्चब्बयन्द्विख्वाः अघमर्शनमन्त्राः द्रुपदादिव मुमुचा नास्विन्नाः स्नातोमलादिव मलादिव पूतं पवित्रेणेवाजमापाः क्षुन्धन्तु मैनसाः ऋग्वेदीयमन्त्राः ततो रात्र्यजायत ततः समुद्रोऽर्णवः समुद्रादर्णवादधिसंवत्सरोऽजायत अहोरात्राणि विश्वस्य मिषतो वशी सूर्याचन्द्रमसौधाता यथा पूर्वमकल्पयत दिवञ्च पृथिवीञ्चान्तरिक्षमथो स्वः उपस्थानमन्त्राः उद्वयन्तमसस्परि स्वाहा पश्यन्त उत्तरं देवं देवत्रासूर्यमगन्मज्ज्योतिरुत्तमम् उदु यञ्जातवेदसन्देवं वहन्ति केतवाहं सूर्यम् मित्रन्देवानामुदगादनीकञ्चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वापृथिवी अन्तरिक्ष सूर्य आत्मा जगतस्तस्थुखश्च तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत् पश्येम शरदाः शतं जीवेम शरदाः शतघुश्रेणुयाम शरदाः शतं प्रब्रवाम शरदाः शतमदीनाः स्याम शरदाः शतं भूयश्च शरदाः शतात् गायत्री आवाहनमन्त्रः तेजोसी शुक्रमस्यामृतमसी धाम नामासि प्रियं देवा नाम नाधिष्ठं देवय जनमसि सूर्य प्रदक्षिणा मंत्रः ओम विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्व तस्पात सम्भुभ्यां अंधमति सम्पातत्रयर्द्यावा भूमि जनयन् देव एकः जपनिवेदन मन्त्रः देवा देवागातु विदो गातुं बिट्वा गातु देव जज्ञगुस्वाहा बातेधाः तर्पण मंत्रा तरादौ पवित्रधारणमंत्र पवित्रे स्थो वैष्णव्यौ सवीतुर्वा प्रसव उत्पूर्म्य पवित्रेण सूर्य सेश्मी तस् पवित्रपते पवित्रपूतमाने तकयम विश्वेदेवाहनमन्त्रौ विश्वेदेवास आगतशृणुताम इमग्गु हवम् एदम्बरेहिर्निखीदत विश्वेदेवाःशृणुते मग्गु हवं मे जे॒ अन्तरिक्षे ज उपदियविष्ठ जे अग्नि जिह्वा उत वाज जतरा आ सदियास्मिन् बरेहि खिमा दयध्वम् पितृमंत्राः उषंतस्त्वा निधि मैजुषंताः समिधि महि उषन्नुषत आवह पित्रेन्ह विखे अत्तवे उदीरतामर उत्परास उन्मध्यम पितरा सौम्यास असुंजयूरवृकार पितरो हवेखु अंगिशसोना पितरो नवगवा अथर्बाणो भृगवा सौम्यास तेखाम्बय॒ज्ञमतौ ज॒ज्ञियानामपि भद्रे सौम॒नसे स्या॑म आयन्तु नः पितराः सो॒म्यासोऽग्निह्वात्ताः पथि॑भिर्दे॒वयानैः अस्मिन् स्वधया मदन्तो धिब्रुवन्तु ते वन्त्वस्मान् ऊर्जं वहन्तीरमृतं घृतं पयाः कीलालं परिसृतं स्वधास्थतर्पयत मे पितृन् पितृभ्यः पीत्रे स्वधायिभ्यः स्वधा नमः पितामहेभ्यः स्वधायभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायिभ्याः स्वधा नमः अक्षन् अक्षन्पितरोमी मदन्तपितरोति तृपन्तपितराः पितराः शुन्धद्वम्ब जे चेह पितरो जे चने हजाऊँ विधम जाऊँ ऊच न प्रविधम तम वेत्थ जति ते जात वेद स्वधाजु सुकृतंजुखस्व मधुबाता मधुक्षरती सिंधवा

नमो वाः पितरो रसाय नमो वाः पितराः शोखाय नमो वाः पितरो जीवाय नमो वाः पितराः स्वधायै नमो वाः पितरो घोराय नमो पितरो पितरोमन्यवे नमो वाः पितराः पितरो नमो वो गृहान्नाः पितरो दत्तसतो पितरो पितरोदेक्मयी तद्वाः पितरोवा सः आधत्तपितरो कुमारं पुःकरसरजम् जथेहुरुखों सत्यमंत्रा ब्रह्मज्ञानम प्रथम पुरस्ता सीमता सुचोबे न आवाह सबुद्धा उपमा अस्यभिष्ठा सतचो निम सतच्वाह दं विष्णुर्विचकदमेत्रेधा निदधे पदं समूढमस्यपाग् सूरे स्वाहा नमस्ते रुद्रमन्यव उतोता इखवे नमः बाहुभ्यामुत ते नमः मित्र चेखणी धृतो वो दस दुम चित्रश्रवस्तम इमं मे श्रुधि हव मदिया च मृणय तामस्यूरा च के सूर्योपा अदृश्रमशियके तव्व्व्व्व्विश्म जना अनु भ्रजनो तो अन उपयाम तो सूर्या भ्रजाइते जो निय भ्रजा सूर्जभ्रजिष्ठभ्रजिष्ठस्वे खवशिभ्रजिष्ठ मनुखिये खु भूयासम हगुसा शुचिखद्व वसुरक्षसोताबे दिखदति सतम नृखद्वर सदृतसद्व्योम सदब्जा गोजा जारेत ऋतजा अद्रिजा ऋतं बृहत् मुखविमार्जनमन्त्रः सम्पर्चसा पयसा सन्तनुभिरगन्महिमनसा शिवेन त्वष्टा सुदत्रोऽभिदधातुरायो विसर्जनमन्त्रः देवा गातुविदो गातुं वित्त्वा गातुमितं मनसस्पत इमन्देवजज्ञ स्वाहा वा धाः दिग्रक्षण मंत्रा रक्षोहण बलगहन वैष्णवीमिदम बलगमुत्किरा जम मे निष्ठ्यो जमनाचाने दमहत बलगमुत्किरा जम मे सनो जम समानो निचखाने दमहन्तं बलगमुत्किरामि जे सबन्धुर्जम सबन्धुर्निचखाने दमहन्तं बलगमुत्किरामि जमे सजातो जम सजातो निचखानोत्कृत्याङ्किरामि रक्षो हणो वोब्लगहनः प्रोक्षामि वैष्णवान् रक्षो हणो वनयामि वैष्णवान् रक्षो हणो वोब्लगहनो वस्त्रेणामि वैष्णवान् रक्षो हणौ वां बलगहना उपदधामि वैष्णवी रक्षो णौ बलगहनौ पर्जुहामि वैष्णवी वैष्णवमसि वैष्णव वा वैष्णवास्थ रक्षसाम्भागोऽसि निरस्तू रक्ष इदमहग्गूं रक्षो भीतिष्ठामीदमहग्गुं रक्षो वबाध इदमहग्गुं रक्षो दमन्तमो नयामि घृ॒ते नद्या वा॑पृथि॒वी प्रोणुवाथाम् वायो॒भे स्तोकानाम॒ग्निराजस्यभे तु॒ स्वाहा स्वाहा कृ॒ते ऊर्ध्वनभसं मारुतं गच्छतम् रक्षोहाचरेखनिरभियो निमयो हते द्रोणे सदस्थमा रक्षोघ्नमन्त्राः कृणुकुवपाजाः प्रसितिन्न पृथिवीं जाहि राजेवाम त्रिख्वीमुप्रसीतीन्द्रूनौस्ता सिद्ध्यक्षसिष्ठ तव भ्रस आशुया पतंत्यनुस्पृश्रिखता शोशुचा नह तपू्यग्ने जुह्वा पतंगान सन्द्रिश्रेजिख्वगुलका प्रतिस्पशो विस्रेजतूर्णीतमो भवापायुर्विशो अस्या अदब्धा जो नो दूरे अघशगुसो जो अंत्यगने माकिष्टे व्यथिरादधरेखीत उदगने तिष्ठ परत्यातानुकुवन्ण्या मित्रा उखता तिग्महेते जोनो अरातिग्गु समिधान चकरेनी चा तंधक्षत सन्न सुखकम ऊर्ध्वो भव प्रतिविध्याद्य अवस्थिरातनु हि जातु जूनांजामिमजामिं प्रमृणीहि शत्रून् अग्नेष्ट्वा तेजसादयामि मङ्गल मङ्गलमन्त्रपाठः आ नो भद्राः जन्तु विश्वतो दब्धासो अपरीतास उद्भिदाः देवानो यथा सदमिदव्रेधे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भ॒द्रा देवा नाग्रातिरभिनो निवर्ततां देवानाग्गुसख्यमुपसेदिमा्वयन् देवान आयुः प्रतिरन्तु जीवसे तान् पूर्वयानि विदाहु महेब् भगं मित्रमदितिं अर्जुमणं वरु॑णग् सोमश्विना सरस्वती नः मयो तन्नोब्बातोमयो भुब्तुभे खजन्तन्माता पृथिवी तत्पिता द्यौः सोमसुतो मयो सुतोमयोभुवस्तदश्विना शृणुतन्धिष्ण्याजुवम् तमीशानञ्जगतस्तस्थुखस्पतिं धियञ्जिन्वमवसे हूमहेभयम् पुखानो जथाभेदसामसद्वृधे रक्षितापायुरदब्धाः स्व॒स्तये स्वस्तिना इन्द्रो वृद्धश्रवा हा स्वस्तिना हा पूखा बिश्ववेदा हा स्वस्तिनस्तारकशो अरिष्टनेमी हि स्वस्तिनो ब्रह्मस्पतिर्दधातु प्रेक्षदशवा मारुता हा प्रश्निमात्रा हा शुभं जवानो अभिदथे खुरागमया अग्निजिह्वामनवाः सूरचक्षसोभिश्वे नो देवा अवसागमन्निह भद्रं कर्णेभिः श्रेणुयामदेवा भद्रं पश्येमाक्षभिर्जजत्राः स्थिरैरङ्गैस्तुष्टु महि॑देवहितञ्जदायुः शतमिन्नु शरदो अन्तिदेवा जत्रानश्चक्रा जरसन्तनूनाम् पुत्रासो जत्र पितरो भवन्ति मा नो अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्राः विश्वेदेवा अदितिः पञ्च जना अदितिर्जात मदितिर्जनित्वं तं पत्नीभिरनुगच्छे मदेवाः

द्यौः शान्तिरन्तरिक्षज्ञं शान्तिः पृथिवी शान्तिरापाः शान्तिरोखधयाः शान्तिः वनस्पतयाः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः समा शांति रेधी जतो यतः समीहसे ततो नो अभयंकुरु शनह कुरु प्रजाभ्यो भयन्नः पशुभ्याः वरुण मंत्रः तत्वा ब्रह्मण बंदमानदाशास्ते जजमान विनोब्ब्बरुणेह बोध्युरशु सन समान प्र मोखी प्रतिष्ठा मंत्र मनोजू जोतिर्जुखतामाजस्य बृहस्पतिर्जज्ञमिमं तनो त्वरिष्टं जज्ञमं दधातु विश्वेदेवास इह मादयन्तामों प्रतिष्ठ मार्जनमन्त्राः आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे जो वा शिवतमो भाजयते हनाः उशतीरिव मातराः तस्मा अरङ्गमामवोजस्य क्षयाय जिन्वथ

ज्योतिहि सूर्या हम सूर्योज्योतिहि स्वाहा आसन मंत्रावु तत्रादो प्रथम मंत्राह सूत्राह ओम वरेखमो शमिसमाना नमुद्यताम मिवसूर्या हम इमंतम अभितिष्ठामिजो माकष्ठाभिदासती

मृतन्दिवी अर्घ मंत्रौ धामन्ते विश्वं भुवना समुद्रे हृदियन्तरायुखी अपामनीके सामिथे ज आभ्रेटस्तमश्या ममधूमन्तां त ऊरमिम् ऋपादूर्धदयीपुरखा हा ततो हाववत्पूना तख्व अभि आचमनीय मंत्रो इमं मे वरुणश्रुधि हवमदिया च मृडय तामस्यूरा चके ततो अभिराड़ जाया तब भीराजो सजातो सजा तो अत्यारिच्छता पश्चाद भूमि मतो पुरा स्नान मंत्रा तस्माद् ज्ञात सर्वहूता समृद्धम् प्रेक्षदात्म्य पशुंस्तांश्चक्रे वायव्यानारण्या ग्राम्याश्च जे पञ्चामृतस्नानमन्त्रौ पञ्चनद्याः सरस्वतीमपि यन्ति सस्रोतसाः सरस्वती, सस्रोत सरस्वती तु पञ्चधासो देशे भवत्सरित गृते सीता मधुना समजता विश्वे विश्वाइर देवाइर रनुमता मारुद्भी हि मधुना मा समजता विश्वाइर देवाइर ऊर्जस्वती पयसा पिन्वमानास्मान् सीते पयसाभ्याववृस्व दुग्धस्नानमन्त्रः पयाः पृथिव्यां पयओखधी खुपयो दिव्यन्तरिक्षे पयो पयस्वतीः प्रदिशाः सन्तु दधिक्रावणो अकारिखञ्जिष्णो खञ्जिष्णो रस्वस्यब्बाजिनाः सुरभिनो मुखाकरत्प्रण आयुगुङ्खिता रिखत इति दधिस्नानमन्त्रः अथ घृतस्नानमन्त्रौ गृतमि मिक्षे गृतमसिया जो निरगृते श्री तो गृतम वसिया धाम अनुखुवधमा वह मादयस्वस्वाहा गृतम ब्रेख हव्यम गृतं गृत ग्रेत पावाना पिबत बसाम्बसा पावानाः पिबतान्तरिक्षस्य हविरसि स्वाहा दिशाः प्रदिश आदिशोऽदिश उद्दिशो दिग्भ्याः स्वाहा मधुस्नानमन्त्राः मधुब्तारिताय ते मधुक्षरन्ति सिन्धवाः मध्विर ना हा संत्वो खधी हि मधुनक्तमुतो कसो मधुमत पार्थि वकुं रजा पिता मधु मानो अब्बनस्पतेर मधु माऊः शर्करास्नानमन्त्रः अपाग्गुं सग्गु सूर्ये संतग्गु समाहितम् अपाग्गुं रसस्यजो रसस्तम्भो गृह्णाम्युक्तममुपयाम गृहीतोऽसीन्द्राय त्वा जुष्ट गृखते जो निरीद्रा जुष्टतम गंधोदकस्ना गंधर्वस्वाश्वासुपरी दधा विश्विष्ट्यजमान पीधीर स्यनड ईडिता उवर्तन स्नानमंत्र अग्ूंशु ना ते अग्ुंषुः पृच्छतां परुखा परुः गन्धस्ते सोममवतु मदाय रसो अच्युताः शुद्धोदकस्नानमन्त्रः शुद्धवालाः सर्वशुद्धवालो मणिवालस्त आश्विनाश्येताश्येताक्षो रुणस्ते रुद्राय पशुपतये कर्णाजामा अवलिप्ता रौद्रा नभो रूपाः पार्जन्याः वस्त्रमन्त्राः सुजातो ज्योतिखासह शर्मवरुथमासदत् स्वाहा

स उश्रेयान् भवति जायमानः तन्धीरासः कवय उन्नयन्ति स्वाध्यो मनसा देवयन्तः यज्ञोपवीतमन्त्रौ यज्ञोपवीतं परमं पवित्रं सहजं पुरस्तात् आयुष्यमग्र्यं प्रतिमुञ्च शुब्रं। यज्ञोपवीतं बलमस्तु तेजः यज्ञोपवितमसि यज्ञस्यत्वा यज्ञोपवीते नो पनैह्यामि तस्मादश्वा अजायन्तजे केचोभयादता तस्मात् रेतस्मात्तस्माज्जाता अजावयाः गन्धमन्त्रौ त्वां गन्धर्वाऽखनौ स्त्वामिन्द्रस्त्वां बृहस्पतिः स्वामुखधे सोमो राजा विद्वान्यक्ष्मादमुच्यत तञ्जज्ञम्बरेहि खिप्रौक्षन्कुरुखञ्जातमग्रताः तेन देवा अयजन्त साध्या रेखयश्च जे अक्षतमन्त्रः अक्षन्नमी मदन्तजवप्रि॒या अधुखत अस्तोखतस्वभानवोऽभिप्रा मतीजो जान्विन्द्रते हरी पुष्पमन्त्रौ उखधीहि प्रतिमो दध्वं पुखपावतीहि प्रसूवरीहि अश्वैव साजित्वारिर वीरुधा पारयष्णवाह जतपुरूखां व्यदधु कथी धाव्यकल्पयन्न मुखं किमस्यासी किम् बाहु किमुरूपादा उच्येते दूर्वामन्त्रः काण्डात्काण्डात्प्ररोहन्तीपरुखाः परुखस्परि एवानो दूर्भे प्रतनुसहस्रेण शतेन च सुगन्धिद्रव्यमन्त्रः अहिरीव भोगैहि परजेति बाहुं जायाहेतिं परिबाध मानह हस्तघनो अविस्वा बयुना निब्बिदवान पुमान संपरिपातु विश्वताह धूपा धूरसि धूर्बधूर्बन्तं धूर्बतन् जोस्मान् धूर्बति तं धूर्बजम् वयन् धूर्बामः देवा नाम सिब्बनहितमग्गू सस्नीतामं पप्रीतामंजुष्टातमं देवहु तमम् ब्राह्मणोऽस्य मुखमासीद्बाहूराजन्याः कृतः ऊरू तदस्य जद्वैश्याः पद्भ्याग् शूद्रो अजायत स्त्वा गायत्रेण छन्दसां गिरस्वद्ुद्रास्त्वा धूपयन्तु गिरस्वदादित्यास्त्वा धूपयन्तु जागते न त्वा देवा वैश्वानरा नुष्टुभे नुष्टुभेन दिन्द्रस्त्वा धूपयतु वरुणस्त्वा धूपयतु विष्णुस्त्वा धूपयतु अश्वस्यत्वा वृष्णाः शक्ना धूपयामि देवयजने पृथिव्याः मखायत्वा मखस्यत्वा शीर्ष्णे अश्वस्यत्वा वृष्णाः शक्ना धूपयामि देवयजने पृथिव्याः मखायत्वा मखस्यत्वाशीर्ष्णे मखायत्वा मघस्यत्वा शीर्ष्णे मखा दीपमन्त्रौ अग्निर्ज्योति्योतिमा वर्चसा वर्चस्वान्न सहस्रदी सहस्रा तांद्रमासो जातचो सूर्जात श्रोत्राद्वायुश्च प्राण नैवेद्य नैवेद्यमंत्रु अन्नपतेऽन्नस्य नो देज्झनमिवस्य सुक्मिणाः प्रप्रदातारन्तारिख ऊर्जन्नो दे हिद्विपदे चतुःपदे नाभ्या आसीदन्तरिक्षग् समवर्तत समवर्तत पद्भ्याम्भूमिर्दिशाः श्रोत्रात्तथा लोकाँकल्पयन् ताम्बूलमन्त्राः उतस्मास्य द्रवतस्तुरण्यताः पार्णन्नवेरनुवातिप्रगर्धिनाेवध्रजतोऽङ्कसम्पदिदधिक्रावणाः सहोर्जातरित्रताः स्वाहा फलमन्त्रः जाः फलिनीर्जा अफला अपुक्पाजाश्च पुष्पिणीः बृहस्पतिप्रसूतास्ता नो मुञ्चन्त्वग्गुहसाः दक्षिणामन्त्रौ यद्दत्तञ्जत्परादानं जत्पूर्तञ्जाश्च दक्षिणाः तदग्निर्वैश्वकर्मणाः स्वर्देवेखुनो दधत। हिरण्यगर्भाः समवर्तताग्रे भूतस्य जाताः पतिरेक आसीत् तदाधारृथिवींदमुतेम्वायि खखाधेम आरार्तिक्य मंत्र जे दवासो दिव्यदशस्थ प्रृथिव्या मध्यदशस्थ अप्सुक्षितो महिनैकादशस्थ देवासो यज्ञमिमञ्जुखध्वम् आरात्रिपार्थिवग्गुरजाः पितुरप्रायिधामभिः दिवाः सदागुंसि बृहति वितिष्ठस स आत्वेखं वर्तते तमाहाम् इदग् हविः प्रजननं मे अस्तु दशवीर सर्वगण स्वस्तये आत्मसनि प्रजासनि पशुसनि लोकसन्य भयसनि अग्निः प्रजां बहुलां मे करोत्वन्नं पयोरेतोऽस्मासु धत् पुष्पाञ्जलिमन्त्राः यज्ञेन यज्ञमयजन्तदेवास्तानि धर्माणि प्रथमान्यासन् ते महिमानः महिमानाः स पूर्वे साध्याः सन्ति देवाः ॐ राजाधिराजाय प्रसह्यः साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यङ्कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ स्वास्ति साम्राज्यं भौज्यं स्वराज्यं वैराज्यं परमेष्ट्यं राज्यं महाराज महाधिपत्यं समंत परयाई स्यात् सार्वभौमः सार्वआयुषान् तादा परार्धात् पृथ्वीयै समुद्रपर्यंताया एकराडिति तदप्येश श्लोकोभिगीतो मरुतः परिवेशतारो मरुत्तस्य वसन्गृहे आवक्षितस्य कामप्रेर विश्वे देवा सभासद इति ओम विश्वातः अक्षूरुतः विश्वातो मुखो अविश्वतो बाहुरुतः विश्वातः पातः संबाहुभ्यान्धमति सम्पतत्रैर्द्या वा भूमि जनयन् देव एकाः प्रदक्षिणामन्त्रौ जेतीर्थानि प्रचरन्तिसरेकाहस्तानि खङ्गिणाः रेखाग्सहस्रयोजने वधन्वानि तन्मसि सप्तास्या संपरिधाय स्त्रीः सप्तसामीधाः कृताः देवा जद्यज्ञन्तनवाना अवदनं उरुखं पशुम्